एकादश स्कन्धः अथ चतुर्विंशोऽध्यायः 24th chapter रागं करहर प्रिया। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि साङ्ख्यं पूर्वै विनिश्चितं यद्विज्ञाय पुमान् सद्यः जह्याद्वैकल्पिकं भ्रमम् आसीये ज्ञानमतो हि अर्थ एकमेवाविकल्पितम् यदा विवेकनिपुणाः आदौ कृतयुगे युगे तन्माया फलरूपेण केवलं निर्विकल्पितं वाङ्मनोगोचरं सत्यं विधासमभवत् तयोरेकतरो हि अर्थः प्रकृतिस्थोभयात्मिका ज्ञानं तु अन्यतमो भावः पुरुषस्थोभिधीयते तमो रजः सत्त्वमिति प्रकृतेः अभवन् गुणाः मया प्रक्षोभ्यमानायाः पुरुषानुमतेन च तेभ्यः समभवत् सूत्रम् महान् सूत्रेण संयुतः ततो विकुर्वतो जातः अहङ्कारो यो विमोहनः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् तन्मात्र इन्द्रियमनसा कारणं चिदचिन्मयः अर्थः तन्मात्रिका जज्ञे तामसानिन्द्रियाणि च तैजसा देवता आसन् एकादश च वै कृतात् मया संज्योतिता भावाः सर्वे संहत्यकारिणः अण्डमुत्पादयामासुः ममायतनमुत्तमम् तस्मिन्नहं समभवम् अंडे सलिल संस्थितौ मम नाभ्यामभूत्पद्मम् विश्वाख्यं तत्र चात्मभूः सपालां विश्वात्मा भूर्भुवस्वरिति त्रिधा देवानाम् ओक आसीत् स्वर्भूतानां देवानाम् ओक आसीत् स्वः भूतानां च भुवः पदम् मर्त्यादीनां च भूर्लोकः सिद्धानां तृतयात् परम् अधोसुराणां नागानां भूमेरेको सृजत् प्रभुः त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मनां योगस्य तमसश्चैव न्यासस्य गतयो मलाः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः अया कालात्मना धात्रा कर्मयुक्तमिदं जगत् गुणप्रवाह एतस्मिन् उन्मज्जति निमज्जति अनुबृहत्कृशस्थूलः यो यो भावः प्रसिद्ध्यति सर्वेऽपि उभयसंयुक्तः प्रकृत्या पुरुषेण च यस्तु यस्यादिरन्तश्च स वै मध्यं च तस्य सन् विकारो व्यवहारार्थो यथा तैजसमार्ति सपार्थिवाः यतुपादाय पूर्वस्तु भावो विकुरुते परम् आदिरन्तो यदा यस्या यत् सत्यमभिधीयते प्रकृतिर्यस्योपादानां पादानम् आधारः पुरुषः परः प्रकृतिर्यस्योपादानम् आधारः पुरुषः परः ततोऽभिव्यञ्जकः कालः ब्रह्म तत्कृतयं स्वहं सर्गः प्रवर्तते तावत् पौर्वापर्येण नित्यशः महान् गुणविसर्गार्थः सिद्ध्यत्यन्तो यावदीक्षणम् विरान्मया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाय विशेषाय कल्पते भुवनैः सह अन्ने प्रलीयते मर्त्यम् अन्नं धानासु लीयते धाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सुः प्रलीयते गन्ध अपश्च स्वगुणे रसे लीयते ज्योतिषरसो ज्योतिरूपे प्रलीयते रूपं वायौ स च स्पर्शे लीयते सोऽपि चाम्बरे अम्बरं शब्दतन्मात्र इन्द्रियाणि स्वयोनिषु योनिर्वैकारिके सौभ्य लीयते मनसीश्वरे शब्दो भूतादिमप्येति भूतादिर्महतिः प्रभुः स लीयते महान् स्वेषु गुणेषु गुणवत्तमः ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये कालो मायामये जीवे जीव आत्मनिमय्यजे
आत्मा केवल आत्मस्थो विकल्पापाय लक्षणः एवं मन्वीक्षमाणस्य कथं वैकल्पिको भ्रमः मनसो हृदि तिष्ठेत योऽग्निवार्कोदयो तमः एष साङ्ख्यविधिः प्रोक्तः संशयग्रन्थिभेदनः प्रतिलोमानुलोमाभ्यां परावरदृशा मया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्विंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।